नमस्ते देवि गायत्री सावित्रि त्रिपदेक्षरे अजरे अमरे माता त्राहिमां भव सागरात् नमस्ते सूर्यसङ्कासे सूर्य मले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते अनन्तकोटिब्रह्माण्डव्यापिनि ब्रह्मचारिणी नित्यानन्दे महामाये परेशानि नमोऽस्तु ते त्वं ब्रह्मा त्वं हरिः साक्षात् मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनौ भगः पूषार्य मामरुत्वांश्च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षांश्च गन्धर्वाप्सरसाङ्गणाः रक्षोभूतपिसाजाश्च त्वमेव परमेश्वरे ऋग्यजुस्सामविद्याश्च अधर्वाङ्गिरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरि ब्राह्मी सरस्वती सन्ध्या तुरीह्या त्वं महेश्वरि तत्सद्ब्रह्मस्वरूपा त्वं किञ्चित् सदसदात्मिका परात्परे गायत्री नमस्ते मातरम्बिके चन्द्रकलात्मिके निचे कालरात्रिस्वधेश्वरे स्वाहाकारेऽग्निवक्त्रे त्वां नमामि जगदीश्वरि नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वसत्कर्मशतानि च मत्तो जातानि देवेसि त्वं क्षमस्व दिने दिने इति श्रीमद्वसिष्ठसंहितायां श्रीगायत्री स्तोत्रम्